शत्रुप्रत्ययान्तानां प्रथमाविभक्तौ कीदृशानि रूपाणि भवन्ति इति वयं पूर्वतने पाठे ज्ञातवन्तः। इदानीं द्वितीयाविभक्तौ तेषां रूपाणि कीदृशानि भवन्ति इति वयं जानीमः। बालकः पठन्नस्ति, शिक्षकः पाठयन्नस्ति इत्यादिषु प्रथमाविभक्तिरूपाणि सन्ति। सामान्यतः द्वितीयाविभक्तिरूपाणि यदा वदामः तदा तानि विशेषणत्वेन प्रयुज्यन्ते, पूर्वं प्रयुज्यन्ते। सामान्यतः यथा पिता पठन्तं बालं दृष्ट्वा हृष्टवान्। पठन्तं बालम्, अत्र पठन्तम् इति रूपं विशेषणमस्ति, बालम् इति तु विशेष्यमस्ति। अतः विशेषणं पूर्वं प्रयुक्तमस्ति, पठन्तं बालम् इति। अग्रे कानिचित् वाक्यानि वयं पठामः। जनाः वनं गच्छन्तं रामम् अवलोक्य रुदितवन्तः। आरक्षकाः अपहरन्तं चोरं बद्धवन्तः। सः पतन्तं बालं दृष्ट्वा हसितवान्। व्याप्नुवन्तं मेघं दृष्ट्वा मयूराः नर्तितवन्तः। धावन्तं मृगं रामः अनुसृतवान्। नृत्यन्तं मयूरम् अवलोक्य सर्पाः पलायितवन्तः। नवनीतं चोरयन्तं कृष्णं गोपी भर्त्सितवती। अर्चयन्तं भक्तं देवः अनुगृहीतवान्। अजानन्तं छात्रं गुरुः उत्थापितवान्। गायन्तं गायकं जनाः प्रशंसितवन्तः। विषयं स्मरन्तं भाषणकारं दृष्ट्वा सर्वे हसितवन्तः। भवान् क्रीडतः बालकान् पश्यतु। स्मरणीयं, पूर्वतनेषु 12 वाक्येषु एकवचनस्य प्रयोगः आसीत्। यथा गायन्तं गायकं, विषयं स्मरन्तं भाषणकारम् इति। अत्र तु बहुवचनस्य प्रयोगः अस्ति। भवान् क्रीडतः बालकान् पश्यतु। क्रीडतः इति बहुवचनरूपं। तूष्णीं तिष्ठतः कर्मकरान् स्वामी आक्षिप्तवान्। सम्यक् उत्तरं वदतः बालकान् आचार्यः श्लाघितवान्। वेदं रक्षतः पंडितान् को वा न मानयति। निन्दतः दुर्जनान् जनाः दूरीकुर्वन्ति। न्यायम् अनुसरतः अधिकारिणः सर्वे आद्रियन्ते। लिखतः छात्रान् मा आह्वय। मार्गं पृच्छन्तं पान्थं प्रति मार्गं दर्शितवान्। अन्तिमे वाक्ये पुनः एकवचनस्य प्रयोगः कृतः अस्ति। इदानीं वयं ज्ञातवन्तः स्याम यत् पुल्लिङ्गे पठन्तम् इति द्वितीया एकवचनान्तं रूपं, बहुवचनान्तं रूपं तु भवति पठतः। एवमेव तिष्ठन्तम् इति द्वितीयाविभक्तौ एकवचनान्तं रूपं, बहुवचने तु तिष्ठतः इति। एवमेव गायन्तं गायतः, स्मरन्तं
स्मरतः, क्रीडन्तं क्रीडतः, वदन्तं वदतः, रक्षन्तं रक्षतः, निन्दन्तं निन्दतः इत्येवम् एकवचनरूपाणि बहुवचनरूपाणि च भवन्ति इति अस्माभिः स्मर्तव्यम्। एतावता शत्रुप्रत्ययान्तरूपाणि पुल्लिङ्गे प्रथमाविभक्तौ द्वितीयाविभक्तौ च कीदृशानि भवन्ति इति वयं ज्ञातवन्तः। अधुना नपुंसकलिङ्गे रूपाणि कीदृशानि भवन्ति इति जानीमः। नपुंसकलिङ्गे गच्छत्, पठत्, लिखत्, हसत् इत्यादीनि रूपाणि भवन्ति इति वयं जानीमः। प्रथमाविभक्तौ एकवचने एवं रूपाणि भवन्ति, बहुवचने तु गच्छन्ति, पठन्ति, हसन्ति इत्यादीनि रूपाणि भवन्ति। उदाहरणं वदामि, तदा स्पष्टं भवति। पुष्पं विकसत् अस्ति इति एकवचनं, पुष्पाणि विकसन्ति सन्ति इति बहुवचनम्। एवमेव फलं पतत् अस्ति इति एकवचनं, फलानि पतन्ति सन्ति इति बहुवचनं रूपम्। यानं गच्छत् अस्ति इति एकवचनं, यानानि गच्छन्ति सन्ति इति बहुवचनम्। इदानीम् अन्यानि कानिचित् उदाहरणवाक्यानि पश्यामः, यत्र शत्रुप्रत्ययान्तस्य नपुंसकलिङ्गरूपस्य प्रयोगः कृतः अस्ति। उद्याने पुष्पं विकसत् अस्ति, संस्कृतप्रचारकार्यं सम्यक् प्रचलत् अस्ति, भवतः अध्ययनं कथं प्रचलत् अस्ति, वृक्षात् पर्णं पतत् अस्ति, यन्त्रागारे यन्त्रं शब्दं कुर्वत् अस्ति, जलबन्धात् जलं निर्गच्छत् अस्ति, चुल्लेः उपरि पात्रे स्थितं क्षीरम् उद्गच्छत् अस्ति, शब्दं कुर्वत् लोकयानं मार्गे अतिष्ठत्, नश्यत् वस्त्रं निर्धने खेदं जनयति, विमानं शब्दं कुर्वत् आकाशात् अपतत्, स्फुरत् नेत्रं शुभम् अशुभं वा सूचयति, आकाशे नक्षत्राणि स्फुरन्ति सन्ति। अत्र अन्तिमवाक्ये बहुवचनस्य प्रयोगः अस्ति, नक्षत्राणि स्फुरन्ति सन्ति इति। मार्गे यानानि गच्छन्ति सन्ति, वृक्षात् पतन्ति पर्णानि वायुना नीतानि, लोके प्रचलन्ति युद्धानि शान्तिप्रियाणां हृदये खेदं जनयन्ति। अत्र अन्तिमेषु चतुर्षु वाक्येषु स्फुरन्ति, गच्छन्ति, पतन्ति, प्रचलन्ति इति नपुंसकलिङ्गे बहुवचनरूपाणि प्रयुक्तानि सन्ति। पूर्वोक्तेषु सर्वेषु वाक्येषु शत्रन्तानां नपुंसकलिङ्गे प्रथमाविभक्तौ कथं प्रयोगः भवति इति वयं ज्ञातवन्तः। इदानीं द्वितीयाविभक्तौ कथं प्रयोगः भवति इति जानीमः। प्रथमाविभक्तौ द्वितीयाविभक्तौ च नपुंसकलिङ्गे रूपाणि तु समानानि एव भवन्ति। यथा उदाहरणानि वयं पश्यामः। मानवः नश्यत् वस्त्रं यथा त्यजति तथा आत्मा नश्यत्
शरीरं त्यजति। वृक्षात् पतन्ति आम्रफलानि बालाः सङ्गृह्णन्ति। सम्यक् कार्यम् अकुर्वत् यन्त्रं तन्त्रज्ञः समीकरोति। युद्धकाले आकाशे गच्छत् शत्रुविमानं सैनिकाः पातयन्ति। नगरात् आगतः ग्रामीणः वेगेन गच्छन्ति यानानि दृष्ट्वा आश्चर्यचकितः। उद्याने विकसन्ति पुष्पाणि पश्यन्तः जनाः सन्तोषम् अनुभवन्ति। पतनात् जातात् व्रणात् स्रवत् रक्तं दृष्ट्वा बालः रोदनं कृतवान्। एतेषु सर्वेषु वाक्येषु द्वितीयाविभक्तिरूपाणि प्रयुक्तानि सन्ति। शत्रुप्रत्ययान्तानि रूपाणि विशेषणानि भवन्ति इति पूर्वमेव उक्तमस्ति। यतः तानि विशेषणानि भवन्ति अतः विशेषणविशेष्यभावस्य सामान्यः यः नियमः अस्ति तं नियमम् एतानि अपि अनुसरन्ति। यथा बालः पठन् अस्ति, अत्र प्रथमाविभक्तेः प्रयोगः अस्ति। पिता बालं दृष्टवान् इति यदा वाक्यं वदामः तदा पिता पठन्तं बालं दृष्टवान् इति वक्तव्यं। वाक्यं दर्शितमस्ति अत्र, पिता पठन्तं बालं दृष्ट्वा हृष्टवान् इति। पिता कं दृष्ट्वा हृष्टवान्? बालं दृष्ट्वा हृष्टवान्। कीदृशं बालं दृष्ट्वा हृष्टवान्? पठन्तं बालं दृष्ट्वा हृष्टवान्। अत्र विशेषणविशेष्यभावः अस्ति इति स्पष्टतया अवगन्तुं शक्यते। शत्रन्ते द्वितीयाविभक्तिरूपाणि पुल्लिङ्गे एवं भवन्ति। गच्छन्तं, गच्छन्तौ, गच्छतः। पठन्तं, पठन्तौ, पठतः। त्रीणि अपि वाक्यानि वदामि। पिता पठन्तं बालं दृष्ट्वा हृष्टवान्। पिता पठन्तौ बालौ दृष्ट्वा हृष्टवान्। पिता पठतः बालान् दृष्ट्वा हृष्टवान्। नपुंसकलिङ्गे तु प्रथमाविभक्तौ द्वितीयाविभक्तौ च रूपाणि समानानि भवन्ति। गच्छत् इति एकवचने, गच्छति इति द्विवचने, गच्छन्ति इति बहुवचने रूपाणि भवन्ति। एवमेव पठत्, पठति, पठन्ति इति रूपाणि। एतानि रूपाणि प्रथमाविभक्तौ द्वितीयाविभक्तौ च समानानि एव भवन्ति। अतः एव विकसत् पुष्पं, स्फुरति नक्षत्रे, गच्छन्ति यानानि इत्यादीनि रूपाणि सिद्धानि भवन्ति। अधुना वयं कांश्चित् अभ्यासान् कुर्मः। प्रथमः अभ्यासः अस्ति, अधः दत्तानि द्वितीयान्तरूपाणि लिखत। अत्र तु एकवचनरूपाणि अस्माभिः लेखनीयानि। उदाहरणं दर्शितमस्ति। क्रीडन् छात्रः इति प्रथमाविभक्तौ अस्ति। अस्माभिः क्रीडन्तं छात्रम् इति लेखनीयम्। अग्रे रुदन् शिशुः। किं लेखनीयम् अस्माभिः? रुदन्तं शिशुम्। पचन् सुरेन्द्रः, पचन्तं
सुरेन्द्रं। खादन् जनकः, खादन्तं जनकं। धावन् अग्रजः, धावन्तम् अग्रजं। पिबन् पितृव्यः, पिबन्तं पितृव्यं। स्खलन् नरेन्द्रः, स्खलन्तं नरेन्द्रम्। आरोहन् शिक्षकः, आरोहन्तं शिक्षकं। चोरयन् गोपालः, चोरयन्तं गोपालम्। उत्तिष्ठन् प्रभाकरः, उत्तिष्ठन्तं प्रभाकरम्। चिन्तयन् आचार्यः, चिन्तयन्तम् आचार्यम्। एतेषु सर्वेषु वाक्येषु वयं द्वितीयाविभक्तौ एकवचनस्य रूपस्य अभ्यासं कृतवन्तः। अग्रिमे अभ्यासे अस्माभिः बहुवचनरूपाणामपि अभ्यासः करणीयः। यथा क्रीडन्तं छात्रं, द्वितीयाविभक्तौ एकवचनरूपमिदं, बहुवचनरूपं भवति क्रीडतः छात्रान् इति। अग्रिमवाक्यानामपि एवमेव अभ्यासः करणीयः। यथा गायन्तं गायकं, गायतः गायकान्। स्मरन्तं नाविकं, स्मरतः नाविकान्। पृच्छन्तं शिक्षकं, पृच्छतः शिक्षकान्। सूचयन्तं नायकं, सूचयतः नायकान्। क्षालयन्तं रजकं, क्षालयतः रजकान्। पश्यन्तं वीक्षकं, पश्यतः वीक्षकान्। अनुसरन्तं पुत्रं, अनुसरतः पुत्रान्। पठन्तं चालकं, पठतः चालकान्। अग्रिमः अभ्यासः किञ्चित् विशिष्टः अस्ति। पठामः। अधस्तनं कोष्ठकं दृष्ट्वा उदाहरणानुसारं गणेशः किं किं कृतवान् इति लिखत। गणेशः कश्चन विशिष्टः पुरुषः अस्ति। तस्य पुत्रः अस्ति, छात्रः अस्ति, शिशुः अस्ति, परिचितः कश्चन वृद्धः अस्ति, स्नेहितः अस्ति, जनकः अस्ति, अनुजः अस्ति। एतेषां विषये सः किं किं कृतवान् इति वयम् एतेषां शब्दानां साहाय्येन वाक्यानि रचयामः। कथमिति चेत् गणेशः पठन्तं पुत्रम् आहूतवान्। कोष्टके तु पठन् पुत्रः इत्यस्ति। अस्माभिः वाक्यं वक्तव्यं गणेशः पठन्तं पुत्रम् आहूतवान्। एवमेव अग्रे गणेशः लिखन्तं छात्रं स्मृतवान्। गणेशः रुदन्तं शिशुम् उन्नीतवान्। गणेशः स्खलन्तं वृद्धं गृहीतवान्। गणेशः गायन्तं स्नेहितं श्लाघितवान्। गणेशः हसन्तं जनकं दृष्टवान्। गणेशः चिन्तयन्तं अनुजं पृष्टवान्। अग्रिमः अभ्यासः अस्ति रेखाङ्कितानां शब्दानां बहुवचनरूपाणि उपयुज्य अधस्तनवाक्यानि पुनः लिखत इति। यथा भवान् जपन्तं भक्तं मा पीडयतु। अत्र
जपन्तं भक्तम् इति शब्दद्वये रेखाङ्कनं कृतमस्ति। अतः भवान् जपतः भक्तान् मा पीडयतु इति अस्माभिः परिवर्तनं करणीयम्। महेशः धावन्तं बालकं स्पृष्टवान्। महेशः धावतः बालकान् स्पृष्टवान्। माता क्षीरं पिबन्तं बालं दृष्टवती। माता क्षीरं पिबतः बालान् दृष्टवती। सन्मार्गे गच्छन्तं सज्जनं जनाः श्लाघन्ते। सन्मार्गे गच्छतः सज्जनान् जनाः श्लाघन्ते। गायन्तं गायकं नर्तकः आहूतवान्। गायतः गायकान् नर्तकः आहूतवान्। भक्त्या नमन्तं साधकं देवी उत्थापितवती। भक्त्या नमतः साधकान् देवी उत्थापितवती। दूरदर्शनं पश्यन्तं पुत्रं जनकः तर्जितवान्। दूरदर्शनं पश्यतः पुत्रान् जनकः तर्जितवान्।